नमो भगवते वासुदेवाय। श्रीमद्वाल्मीकिरामायणं किष्किन्धाकाण्डं सप्तमः सर्गः। रामसमाश्वासनम्। एवमुक्तस्तु सुग्रीवः रामेणार्तेन वानरः अब्रवीत् प्राञ्जलिर्वाक्यं सबाष्पं बाष्पगद्गदः। न जाने निलयं तस्य सर्वदा पापरक्षसः सामर्थ्यं विक्रमं वापि दौष्कुले यस्य वा कुलं सत्यं ते प्रतिजानामि त्यज शोकमरिन्दम करिष्यामि तथा यत्नं यदा प्राप्स्यसि मैथिलीं रावणं सगनं हत्वा परितोष्यात्मपौरुषं तथास्मि कर्ता न चिराद् यथा प्रीतो भविष्यसि। अलं वैक्लव्यमालम्ब्य धैर्यमात्मगतं स्मर त्वद्विधानाम सदृशम् ईदृशं विद्धि लाघवम्। मयापि व्यसनं प्राप्तं भार्याहरणजं महत् न चाहमेवं शोचामि न च धैर्यं परित्यजे। नाहं तामनुशोचामि प्राकृतो वानरोऽपि सन् महात्मा च विनीतश्च किं पुनर्धृतिमान् भवान्। बाष्पमापतितं धैर्याद् निग्रहीतुं त्वमर्हसि मर्यादां सत्त्वयुक्तानां धृतिं नोत्स्रष्टुमर्हसि। व्यसने वार्तकृच्छ्रेवां भये वा जीवितान्तके विमृशन् वै स्वया बुद्ध्या धृतिमान् नावसीदति। बालिशस्तु नरो नित्यं वैक्लव्यं योऽनुवर्तते समज्जत्यवशोके भाराक्रान्ते वनौर्जले। येषोऽञ्जलिर्मया बद्धः प्रणयात् त्वां प्रसादये पौरुषं श्रयशोकस्य नान्तरं दातुमर्हसि। ये शोकमनुवर्तन्ते न तेषां विद्यते सुखं तेजश्च जीयते तेषां न त्वं शोचितुमर्हसि। शोकेनाभिप्रपन्नस्य जीविते चाभिसंशयः सशोकं त्यज राजेन्द्र धैर्यमाश्रय केवलं। हितं वयस्य भावेन ब्रूमि नोपदिशामि ते वयस्यतां पूजयन्मे न त्वं शोचितुमर्हसि। मधुरं सान्त्वितस्तेन सुग्रीवेण स राघवः मुखम् अश्रुपरिक्लिन्नं वक्त्रान्तेन प्रमार्जयन्। प्रकृतिस्तस्तु काकुत्स्थः सुग्रीववचनात् प्रभुः सम्परिष्वज्य सुग्रीवम् इदं वचनमब्रवीत्। कर्तव्यं यद्वयस्येन स्निग्धेन च हितेन च अनुरूपं च युक्तं च कृतं सुग्रीव तत्त्वया। एष च प्रकृतिस्थोऽहम् अनुनीतस्त्वया सखे दुर्लभो हीदृशो बन्धुः अस्मिन् काले विशेषतः। किं तु यत्नस्त्वया कार्यः मैथिल्या परिमार्गणे राक्षसस्य च रौद्रस्य रावणस्य दुरात्मनः। मया च यदनुष्ठेयं विस्रब्धेन तदुच्यतां वर्षास्विव च सुक्षेत्रे सर्वं सम्पद्यते मयि। मया च यदिदं वाक्यम् अभिमानात् समीरितं तद्वया हरिशार्दूल तत्त्वमित्युपधार्यताम्। अनृतं नोक्तपूर्वं मे न च वक्ष्ये कदाचन एतत्ते प्रतिजानामि सत्येनैव शपामि ते। ततः प्रहृष्टसुग्रीवः वानरैः सचिवैः सह राघवस्य वचः श्रुत्वा प्रतिज्ञातं विशेषतः। एवमेकान्तसम्पृक्तौ ततस्तौ नरवानरम् उभावन्योन्यसदृशं सुखं दुःखं प्रभाषताम्। महानुभावस्य वचो निशम्य
हरिर्नराणां वृषभस्य तस्य कृतं समेने हरिवीरमुख्यः तदा स्वकार्यं हृदयेन विद्वान्। इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां किष्किन्धाकाण्डे रामसमाश्वासनं नाम सप्तमः सर्गः। श्रीदाशरथाय विद्महे सीतावल्लभाय धीमहि तन्नो राम प्रचोदयात्। जानकीकान्तस्मरणं जय जय राम राम।